प्रिय दर्शकाः, अद्य अस्माभिः साकं साक्षात्काराय उपस्थितः अस्ति केन्द्रीय संस्कृत विश्वविद्यालयस्य साहाचार्यः अथ च प्रकाशन विभागस्य संयुक्त निदेशकः डॉक्टर टी गणेश पंडितः। आचार्यवर्य, वार्तावली कार्यक्रमे भवतां हार्दं स्वागतं करोमि। वार्तावल्याः सर्वेभ्यः संस्कृतबन्धुभ्यः मम नमस्काराः। एवञ्च ये प्रेक्षकाः सन्ति वार्तावल्याः तेभ्यः अपि मम नमस्काराः। महोदय, सर्वादौ अहं प्रष्टुमिच्छामि यत् सद्य एव यूनेस्को संस्थायाः विश्वैषिया प्रशान्तक्षेत्रीय स्मृतिसञ्चिकायां त्रयाणां ग्रन्थानां संयोजनम् अभवत्। तेषु रामचरितमानस, ध्वन्यालोकः, सहृदयालोचन इति अस्ति, अथ च पञ्चतन्त्रम्। एतेषां ग्रन्थानां वैशिष्ट्यं किमस्ति? उत्तमः प्रश्नः एषः महोदय। यद्यपि पञ्जिकायाम् अद्यावधि 11 ग्रन्थाः योजिताः सन्ति, ऋग्वेदादयः ग्रन्थाः अपि तत्र वर्तन्ते। एकैकस्यापि ग्रन्थस्य वैशिष्ट्यं वर्तते। तत्रादौ पञ्चतन्त्रं वयं परिशीलयामः चेत् पञ्चतन्त्रं क्रिस्तोः पूर्वं तृतीयशतके विष्णुशर्मणा रचितं वर्तते। अयमेकः मनोवैज्ञानिकः कथाग्रन्थः वर्तते। अन्यौ द्वौ यौ ग्रन्थौ वर्तेते, तत्र द्वितीयः ग्रन्थः भवति आनन्दवर्धनाचार्येण लिखितः सहृदयालोकः इत्येषः ग्रन्थः। काश्मीरदेशजेन आनन्दवर्धनाचार्येण 9मे शतके अयं ग्रन्थः लिखितः वर्तते। एषः लक्षणग्रन्थः वर्तते। तृतीयः ग्रन्थः रामचरितमानसम् अथवा तुलसीरामायणम् इति यदुच्यते, सः ग्रन्थः महाकाव्यग्रन्थः वर्तते। लोकभाषायां लिखितः ग्रन्थः एषः। एवञ्च एकः कथाग्रन्थः, अन्यः लक्षणग्रन्थः, इतरः अथवा तृतीयः यः ग्रन्थः वर्तते महाकाव्यग्रन्थः लोकभाषायां लिखितः वर्तते। एवं त्रयः अपि ग्रन्थाः विशिष्टाः एव सन्ति। हिन्दीभाषायां यद्यपि रामचरितमानसं वर्तते, परन्तु संस्कृतपदभूयिष्ठं वाल्मीकिरामायणाधारितं वर्तते इत्यतः त्रयाणामपि ग्रन्थानां वैशिष्ट्यं सुतरां वर्तते। मम द्वितीयः प्रश्नः अस्ति यत् ध्वन्यालोकः साहित्यशास्त्रीयग्रन्थः लोचनव्याख्यानसहितश्च लोके प्रसिद्धः। एतस्य ग्रन्थस्य सहृदयालोक इति नाम्ना योजने का युक्तिः, किं कारणम्? अयम् एकः अतीव क्लिष्टः प्रश्नः वर्तते। यतः सहृदयालोकः, सहृदयहृदयावलोकः, काव्यालोकः इत्येतानि नामान्तराणि अपि ध्वन्यालोकस्य वर्तते। तेन ब्रूमः सहृदयमनः प्रीतये तत्स्वरूपं योऽर्थः सहृदयश्लाघ्यः इत्येवं बहुत्र आनन्दवर्धनाचार्यः सहृदयशब्दं प्रयुङ्क्ते। आनन्दवर्धनाचार्येण ध्वन्यालोकः लिखितः, यश्च लोके सहृदयालोक नाम्ना प्रसिद्धः वर्तते। तस्य व्याख्यानं लिखितम् अभिनवगुप्तपादेन लोचनम् इति। अभिनवगुप्तपादेन लोचनम् अभिनवभारती इति नाट्यशास्त्रस्यापि व्याख्यानं लिखितं वर्तते। अत्र वैशिष्ट्यं नाम वृत्तिकारः, कारिकाकारः, लोचनकारः इति व्यवहारः दृश्यते। वृत्तिकारः अन्यः, कारिकाकारः अन्यः, लोचनकारः अभिनवगुप्तः, तत्र सन्देहः वा विवादो वा नास्ति। परन्तु वृत्तिकारः अन्यः, कारिकाकारः अन्यः इति केचन वदन्ति। सहृदयः इति कश्चन वर्तते, तेन लिखितः भवति कारिकाभागः। वृत्तिभागस्तु आनन्दवर्धनाचार्येण सरस्वत्यास्तत्त्वं कविसहृदयाख्यं विजयते इति केचन, तत्र कविः इत्युक्ते आत्मानं सूचयति आनन्दवर्धनः, सहृदय नाम कश्चन अस्ति इति केचन आक्षेपं कुर्वन्ति। परन्तु अधिकाधिकाः वदन्ति यत् आनन्दवर्धनाचार्यः एव वृत्तिकारः वर्तते, आनन्दवर्धनाचार्यः एव कारिकाकारोऽपि वर्तते इति। लोचने कुत्रचित् अभिनवगुप्तः वृत्तिकारस्तु कारिकाकारः इति पृथक् निर्देशं करोति इति कारणेन कुत्रचित् मूलग्रन्थकृत् इति निर्दिशति, अन्यत्र ग्रन्थकृत् इति निर्दिशति इत्यतः केवलं वैचित्र्यमात्रमेव तत्र, परन्तु वास्तविकरूपेण यदि परिशीलयामः द्वयोर्मध्ये भेदः नास्ति इत्यतः वृत्तिकारोऽपि एकः एव आनन्दवर्धनः एव, कारिकाकारोऽपि आनन्दवर्धनः एव। एवञ्च सहृदयालोकः नाम ध्वन्यालोकः इति अधिकाधिकानां मतं वर्तते। एतद्विषये इतोपि मात्रकाणाम् अध्ययनं करणीयम् अस्ति, गवेषणीयं बहु किञ्चित् वर्तते अत्र।
एतद्विषये। आचार्यवर्य, रामचरितमानसं लोकभाषायां लिखितं, तत्र ध्वन्यालोकपञ्चतन्त्रग्रन्थाभ्यां का वा भिन्नता भवता परिलक्षिता? अद्यत्वे महोदय सर्वेपि सरल मार्गम् अवलम्बन्ते। सरलसंस्कृतेन वयं व्यवहारं कुर्मः इति। रामायणं वाल्मीकिना सरलसंस्कृतेन एव लिखितं, परन्तु जनानां सौकर्याय स्वान्तसुखाय तुलसीदासेन सरलातिसरलभाषायां हिन्दीभाषायाम् अवधि इति उच्यते, हिन्दीभाषायां रामचरितमानसं लिखितं। यदपि रामायणे वाल्मीकिना प्रतिपादितमस्ति तदेव स्वान्तसुखाय मया रामचरितमानसरूपेण अथवा इदानीं लोके तुलसीरामायणम् इति उच्यते तद् मया लिखितम् इति उच्यते। सरलशैल्या लिखितं रामचरितमानसं यद्वर्तते तस्य पद्यानामपि मूलं भवति अस्माकं वेदशास्त्रपुराणानि एव। अतः यद्यपि संस्कृतपदभूयिष्ठः लोकभाषायां विद्यमानः ग्रन्थविशेषः वर्तते रामचरितमानसं, परन्तु एते त्रयः ग्रन्थाः भारतीयज्ञानपरम्परायाः द्योतकाः एव। अतः त्रयाणामपि ग्रन्थानां महन् महत्त्वं वर्तते। पञ्चतन्त्रम् इति मनोवैज्ञानिकदृष्ट्या अपि प्रसिद्धं वर्तते, तत्र मनोवैज्ञानिकम् औचित्यं किमस्ति? पञ्चतन्त्रम् इत्यत्र पञ्चतन्त्राणि सन्ति, पञ्च उपायाः इत्यपि वक्तुं शक्यते। अमरसिंहस्य राज्ञः अमरसिंहस्य मूर्खपुत्रान् समुद्धर्तुं विष्णुशर्मणा कश्चन अभिनवः प्रयासः तदानीन्तनकाले क्रिस्तोः पूर्वमेव कृतः। यद्यपि राज्ञः पुत्राः सन्ततयः, अतः तेषां शिक्षणाय सुयोग्यान् शास्त्रपण्डितान् योजयितुं शक्नोति स्म राजा, परन्तु ते तावत् वेदशास्त्रेभ्यः विमुखाः आसन्। कथमपि मम पुत्राः मम सन्ततिः सुशिक्षिता भवेत्, मम पुत्राः शिक्षिताः भवेयुः, आगामिनि काले राज्यभारं वहेयुः इति बुद्ध्या कः एतान् मूर्खान् समुद्धर्तुं प्रभवति इति विचिन्त्य विष्णुशर्माणं तत्र योजितवान्। विष्णुशर्मा यथा अन्ये पाठयन्ति तथा अहं पाठयामि, तर्हि एते उद्धर्तुं नैव शक्नुवन् एतान् उद्धर्तुं नैव शक्नुमः इति विचिन्त्य कथामुखेन सः तान् सर्वान् प्रबोधितवान्। कश्चन मनोवैज्ञानिकः विधिः तत्र प्रयुक्तः वर्तते, अतः अयं ग्रन्थः अतीव विशिष्टः वर्तते। मनोवैज्ञानिकदृष्ट्या तु अद्यापि बहवः तस्य ग्रन्थस्य अध्ययनं कुर्वन्ति, अनुसन्धानञ्च कुर्वन्ति। आचार्यवर्य, केन्द्रीयसंस्कृतविश्वविद्यालयः एतादृशग्रन्थानां प्रकाशनं करोति वा? अवश्यं। केन्द्रीयसंस्कृतविश्वविद्यालयः संसदः अधिनियमेन स्थापितः एकः विश्वविद्यालयः वर्तते। केन्द्रीयसंस्कृतविश्वविद्यालयेन आचार्याणां कुलपतीनां श्रीनिवासवर्खेडिवर्याणाम् आध्वर्ये अद्यावधि इदानीं 500 पुस्तकानि प्रकाशितानि सन्ति। भारतीयज्ञानपरम्परा केन्द्रितानि विविधशास्त्रसम्बद्धानि कलासम्बद्धानि विभिन्नक्षेत्रसम्बद्धानि पुस्तकानि अत्र प्रकाशितानि सन्ति। इदानीं युनेस्को पञ्जिकायां यानि पुस्तकानि योजितानि सन्ति तेषु पुस्तकेषु वेदस्य पुस्तकानि अस्माभिः प्रकाशितानि सन्ति। शिक्षामन्त्रालयस्य सहयोगेन एव अस्माभिः रामचरितमानसस्यापि 4 भागेषु प्रकाशनं प्राक्तनराष्ट्रीयसंस्कृतनाम्ना प्रकाशितं वर्तते। रामचरितमानसस्यापि प्रकाशनम् अस्माभिः सम्पादितं वर्तते। एवमेव ध्वन्यालोकदर्शनम् इति ध्वन्यालोकस्य विमर्शनात्मकः ग्रन्थः कश्चन विगतवर्षे एव अस्माभिः सम्पादितः वर्तते। एवं केन्द्रीयसंस्कृतविश्वविद्यालयः सर्वदा संस्कृतेन भारतीयभाषासु विशिष्टानां भारतीयज्ञानपरम्परायाः प्रचारकाणां ग्रन्थानां प्रकाशनं करोति। ये च तादृशकार्यं कुर्वन्ति तान् प्रोत्साहयति च। अतः केन्द्रीयसंस्कृतविश्वविद्यालयः एतेषु कार्येषु केन्द्रसर्वकारस्य नोडल् एजेन्सी रूपेण अधिकृतसंस्थारूपेण अपि कार्यं करोति इत्यतः केन्द्रीयसंस्कृतविश्वविद्यालयस्य एतादृशेषु कार्येषु भूमिका अवश्यं भवति। आचार्यवर्य, भवता अस्मत् कार्यक्रमाय समयः कल्पितः, तदर्थं भूरिशः धन्यवादः। नमो नमः। नमो नमः। धन्यवादाः सर्वेभ्यः।